Hare Krishna Prabhuji, can you please make me host? Yes, thank you, Prabhuji. Prabhuji, I want you to make me host, not co-host. Ah, yes, thank you, thank you. Thank you so much. Hare Krishna. I would request all the reciters, please add chapter number to your name, or else you can raise your hands. And the reciters' video should be on while reciting the shlokas. Thank you. Hare Krishna, welcome to all the dear devotees to this Shloka recitation program. On the auspicious day of Ekadashi, we are going to recite the entire 700 shlokas of Bhagavad Gita, which has directly come from lotus mouth of Lord Sri Krishna. So, with the association of devotees, reciting shlokas has immense benefit, and it's really very auspicious, considered as very auspicious. Let us start with the prayer. Before that, I would request all the participants stay muted and follow the reciter. At the end of the each chapter, I'm going to unmute you all and let us chant Hare Krishna Mahamantra twice and continue to the next chapter. And also, I would request to all the reciters, please, your video should be on. You please on your video while reciting, and background noise shouldn't be there. Take care of your audio. Check the audio before starting the recitation. And also, please raise your hand.
If you cannot add chapter number to your name, please raise your hand. Let us start with the prayer. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Om Ajnanatimidandhasya Jnananjanashalakaya Chakshurunmilitam Yena Tasmai Shri Gurave Namaha. Shri Chaitanya Manobhishtam Sthapitam Yena Bhutale Swayam Rupaha Kada Mahyam Dadati Swapadantikam. Vandeham Shri Guru Shri Yuta Padakamalam Shri Gurun Vaishnavamscha Shri Rupam Sagrajatam Sahagana Raghunathanvitam Tam Sajivam Sadvaitam Savadhutam Parijana Sahitam Shri Krishna Chaitanya Devam Shri Radha Krishna Padan Sahagana Lalita Shri Vishakhanvitamscha Nama Om Vishnupadaya Krishna Prestaya Bhutale Shrimate Bhaktivedanta Swamin iti namine. Namaste Saraswate Devi Gauravani Pracharine Nirvishesha Shunyavadi Paschatya Deshatarine. Vancha kalpatarubhyascha kripa sindhubhya eva cha patitanam pavanebhyo vaishnavebhyo namo namaha. Namo mahavadanyaya krishna prema pradayate krishnaya krishna chaitanya namni gauratvishe namaha. He Krishna Karuna Sindhu Dinabandhu Jagatpate Gopesha Gopika Kanta Radha Kanta Namostute Tapta Kanchana Gaurangi Radhe Vrindavaneshwari Vrishabhanusute Devi Pranamami Hari Priye. Jai Shri Krishna Chaitanya Prabhu Nityananda Shri Advaita Gadadhara Shrivasadi Gaura Bhakta Vrinda. Hare Krishna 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 Hare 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 Rama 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 Hare Hare. Let us start with Gita Mahatmya. So Gita Mahatmya, which was it's composed by Adi Shankaracharya, which explains the importance of reading, the benefits of reading Bhagavad Gita. Yes, Shobha Mataji, do you have the PPT with you? Hare Krishna Mataji. Yes, I have. I will can you please share it, Mataji? Yeah, sure. I will stop sharing the screen. You can share. Can you see it, Mataji? Yes, Mataji. Thank you, Mataji. Atha Gita Mahatmya Gita Shastram Idam Punyam Yaha Pathet Prayatha Puman Vishnu Padamavapnoti Bhaya Shokadivarjitaha. If one properly follows the instructions of Bhagavad Gita, one can be freed from all the miseries and anxieties of life. One will be freed from all fears in this life, and one's next life will be spiritual. Gita dhyayana shilasya pranayama parasya cha naiva santi hi papani purva janma kritani cha. If one reads Bhagavad Gita very sincerely and with all seriousness, then by the grace of the Lord, the reactions of his past misdeeds will not act upon him. Maline mochanam pumsam jalasnanam dine dine sakrit gitam bhasi snanam
samsara malanashanam. One may cleanse himself daily by taking a bath in water, but if one takes a bath even once in the sacred Ganges of water of Bhagavad Gita, for him the dirt of material life is altogether vanquished. Gita Sugita Kartavya Kimmani Shastra Vistare Ya Swayam Padmanabhasya Mukha Padmadvini Srita. Because Bhagavad Gita is spoken by the Supreme Personality of Godhead, one need not read any other Vedic literature. One need only attentively and regularly hear and read Bhagavad Gita. In the present age, people are so absorbed in mundane activities that it is not possible for them to read all the Vedic literatures, but this is not necessary. This one book, Bhagavad Gita, will suffice because it is the essence of all Vedic literatures, and especially because it is spoken by the Supreme Personality of Godhead. Bharatamrita sarvasvam Vishnurvaktradvinisritam Gita Gangodakam Pitva Punarjanmana Vidyate. One who drinks the water of the Ganges attains salvation. So what to speak of one who drinks the nectar of Bhagavad Gita? Bhagavad Gita is the essential nectar of the Mahabharata, and it is spoken by Lord Krishna himself. Sarvopanishado gavo dogdha gopalanandanaha partho vatsaha sudhir bhokta dogdham gitamritam mahat. This Gita Upanishad, Bhagavad Gita, the essence of all the Upanishads, is just like a cow, and Lord Krishna, who is famous as a covered boy, is milking this cow. Arjuna is just like a calf, and learned scholars and pure devotees are to drink the nectarian milk of Bhagavad Gita. Ekam Shastram Devaki Putra Geetam Eko Devo Devaki Putra Eva Eko Mantrastasya Namani Yani Karma Pekam Tasya Devasya Seva. Let there be one scripture only, one common scripture for the whole world, Bhagavad Gita. Let there be one God for the whole world, Sri Krishna. Let there be only one hymn, one mantra, one prayer, the chanting of his name. Hare Krishna, Krishna Krishna, Hare Hare. Hare Rama, Rama Rama, Hare Hare. Let there be one work only, the service of the Supreme Personality of Godhead. Hare Krishna. Thank you, Shobha Mataji. Hare Krishna. Yes, let us start with the first chapter. Mataji, can you please share the screen? Sure, Mataji. Yes, Hare Krishna. Is it visible? Yes, Mataji, it's visible. Yes, Bhavana Singh Mataji, please unmute and start reciting. Please take care of your background noise. It is the background noise. Take care of background noise. Shri Paramatmane Namaha. Mataji, am I clear? Yes, yes. Atha Prathamodhyayah Arjun Vishad Yogah Dhritarashtra Uvacha Dharmakshetre Kurukshetre Samaveta Mamakaf Pandavashaiva Kim Kurvat Sanjaya Sanjaya Uvacha दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजा वचनम् अब्रवीत् पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं च मूं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा महेश्वासा भीमार्जुन समायुधि युयुत्थानो विराटश्च द्रुपदश्च महारथः दृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित्
कुन्तिभोजश्च सैभ्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रौ द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टा ये तान्निबोध द्विजोत्तम नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागम् अवस्थिता भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं कुरु वृद्ध पितामहः सिंहनादं विनद्योच्चैः शङ्खं दद्मौ प्रतापवान् ततः शङ्खाश्च भैर्यश्च पणवानक गोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मूलोऽभवत् ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः पाञ्चजन्यं हृषीकेशः देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मावृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सन्देवश्च सुघोषमणि पुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दद्मुः पृथक् पृथक् सघोषो धार्तराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुदम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमः महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत यावदेतानिरीक्षेऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रण्यसमुद्यमे योत्स्यमानानवेक्षेऽहं य एतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेर्युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो ऋषिकेशः गुडाकेशेन भारत
सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति तत्रापश्यति स्थान् पार्थ पित्रोऽनथ पितामहान् आचार्यन् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा स्वशुरासुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धून् वसिष्ठान् कृपया परयाविष्टः विषीदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितं सीदन्तीं मम गात्राणि मुखं च परिशुष्यति वेपथुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं स्रंसते हस्तात् त्वक्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमितानि च पश्यामि विपरीतानि केशव न च श्रेयो नुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किन्नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नः राज्यं भोगः सुखानि च न इमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्यः पितरः पुत्राः तथैव च पितामहः मातुला श्वशुराः पौत्राः शालाः सम्बन्धिनस्तथा एतान् हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतुः किन्नु मही कृते निहत्य धार्तराष्ट्रान्नः का प्रीतिः स्यात् जनार्दन Hare Krishna, पापमेवास्म Mataji. Mataji, you are clubbing two slokas together, Mataji. It's not like that. One sloka is finished, Janardana. Now you start from the this 36 sloka. Okay, Mataji. Don't club पाप two slokas together. Different okay slokas. Yes. Now you Hare start Krishna from Papa Meva. Yes. papameva okay just a From minute there you Mataji start. That is a different sloka. पापम् एवाश्रयद अस्मान् हत्वैतान् अततायिनः तस्मान्नरः व्ययं हन्तुं धृष्टराष्ट्रान् स्वभावन्दव So Bandhavan. स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः श्याममाधव यद्यपि एते न पश्यन्ति लोभोपहत चेतसः कुलाक्षया कृत्स्नं दोषं मित्राद्रोहे च पातकं कथं नान्येनम् अस्माभिः पापद अस्मान् निवर्तितुं कुलक्ष्य कृतं दोषं प्राप्तस्यद्भिर्गजनार्दन कुलाक्षे प्रणाशयन्ति कुलाधर्मा सनातनः धर्मिणास्ते कुलं कृत्स्नम् अधर्मो विवत्युत अधर्मा बिभत्व बिभवत् कृष्ण प्रद्युष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते
वर्णसङ्करः सङ्करो नारकायैव कुलानां कुलस्य च पतन्ति पित्रो येषां लुप्तपिण्डोदकाक्रियः दोषैरेतैः कुलग्नानां वर्णसङ्करकारकैः उत्सादयन्ते जाति धर्मा कुला धर्माश्च शाश्वतः उत्सानः कुलः धर्माणां मानुष्याणां जनार्दन नारके नित्यं वासो भवति त्यय अनुशुषमा अहो बत महत्पापं कर्तुं व्यवस्थिता वयं यद् राज्यसुखलोभेन हन्तुं स्वजनम् उद्यतः यदि माम् अप्रकृतिकारम् अष्टरं शस्त्रपाणयः धारतास्त्राणि हन्युस्तन्मे क्षमातरं भवेत् संजय उवाच एवम् उक्त्वार्जुन सांख्ये रथोपस्थ उपविशत विसर्जय सशरं चापं शोकासंविघ्नमानसा ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे अर्जुन विषाद योगो नाम प्रथमोऽध्याय। Hare Krishna, हरे कृष्णा Krishna, हरे कृष्णा Hare कृष्णा Hare, हरे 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 राम हरे राम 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 हरे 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 राम Hare Krishna. Prema Nagesh, please raise your hand. I don't know, only Prema is here. No Prema Nagesh. Say what name you have given while means nominating for this. While giving your name, please you have to enter the same name only. Otherwise, it would be confusing for me. Prema Nagesh. Prema is there. Is that the same person? I don't know. Hare Krishna. Please unmute. Hare Krishna. ಹರೇ ಕೃಷ್ಣ ಮಾತಾಜಿ ಪ್ರೇಮನ ರಿಸೈಡ್ ಮಾಡ್ಲಾ ಮೇಡಮ್? ಹಾ ಮಾಡಿ. ಓಂ ಶ್ರೀ ಪರಮಾತ್ಮನೇ ನಮಃ. ದ್ವಿತೀಯೋಧ್ಯಾಯಃ ಸಾಂಖ್ಯಯೋಗಃ. ಸಂಜಯ ಉವಾಚ ತಂ ತಥಾ ಕೃಪಯಾವಿಷ್ಟಂ ಅಶ್ರುಪೂರ್ಣಾಕುಲೇಶನಂ ವಿಷೀದಂತಮಿದಂ ವಾಕ್ಯಂ ಉವಾಚ ಮಧುಸೂದನಃ. ಶ್ರೀ ಭಗವಾನ್ ವಾಚ ಕುತಸ್ತ್ವಾಕಶ್ಮಲಮಿದಂ ವಿಷಮೇ ಸಮುಪಸ್ಥಿತಂ ಅನಾರ್ಹ್ಯಜುಷ್ಟಂ ಅಸದ್ಯಂ ಅಕೀರ್ತಿಕರಮರ್ಜುನ ಕ್ಲೈವ್ಯಂ ಆಸ್ಮಗಮಹಂ ಪಾರ್ಥನೈತತ್ವಯುಪಪದ್ಯತೆ ಕ್ಷುದ್ರಂ ಹೃದಯ ದೌರ್ಬಲ್ಯಂ ತಕ್ಯೋ ಉತ್ತಿಷ್ಠ ಪರಂತಪ. ಅರ್ಜುನ ಉವಾಚ ಕಥಂ ಭೀಷ್ಮಂ ಅಹಂ ಸಂಖ್ಯೆ ದ್ರೋಣಂ ಚ ಮಧುಸೂದನ ಇಷುಭಿಃ ಪ್ರತೀಯೋತ್ಸ್ಯಾಮಿ ಪೂಜಾರ್ಹವರಿಸೂದನ. ಗುರುಹನತ್ವಾ ಹಿ ಮಹಾನುಭಾವಾನ್ ಶ್ರೇಯೋ ಭುಕ್ತಂ ಭೈಕ್ಷಮಪೀಹ ಲೋಕೆ ಹತ್ವಾರ್ಥಕಾಮಾಂಸು ಗುರೂನಿಹೈವ ಭುಂಜೀಯ ಭೋಗಾನ್ ರುಧಿರ ಪ್ರದಿಗ್ಧಾನ್ ನ ಚೈತ್ವ ವಿದ್ವಾ ಕತರನ್ನ ಗರೀಯೋ ಯದ್ವಾ ಜಯೇಮ ಯದಿ ವಾ ನ ಜಯೇಯುಃ ಯಾನೇವ ಹತ್ವಾ ನ ಜಿಜೀವಿಷಾಮಸ್ತೇವ ಸ್ಥಿತಾ ಪ್ರಮುಖೇ ಧಾರ್ತರಾಷ್ಟ್ರಾಃ. ಕಾರ್ಪಣ್ಯದೋಷೋಪಹತಃ ಸ್ವಭಾವಃ
पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयसान्निश्चितं ब्रूहि तन्मे शिष्येस्तेऽहं शाधिमां त्वा प्रपन्नं न हि प्रपश्यामि ममापनुद्या यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नमुद्धं राज्यं सुराणामपि चाधिपत्यम्। संजय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेश परन्तपः यनयोत्स इति गोविन्द मुक्त्वा तूष्णं बभूवः। तमुवाच ऋषिकेशः प्रहसन्निह भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः। श्रीभगवानुवाच अशोच्यनन्व अशोचस्त्वं प्रज्ञावादांश भाषसे गतासु न गतासु च नानुशोचन्ति पंडिताः न त्वेवाहं जातु नासं न त्वं नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतं परम्। देहिन्नोऽस्मिन् यथा देहे कौमारै यौवनं जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र न मुह्यति। मात्रा स्पर्शास्तु कौन्तेय शीतोष्ण सुख दुःखदाः आगमापायिनो नित्यास्तान्ति तीक्ष्णस्व भारत। यं हि न व्यथयन्त्येते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोऽमृतात्वाय कल्पते। न सतो विद्यते भावो न भावो विद्यते सतः उभयोरपि दृष्टोऽन्तस्त्वयोनस्तत्त्वदर्शिभिः। अविनाशि तु तद्विद्धि येन सर्वमिदं ततत् अविनाशम् अव्यस्यास्य न कश्चित् कर्तुमर्हसि। अभिवन्तः अन्तवन्त इमे देहा नित्यस्योक्ता शरीरिणः अनाशिनो अप्रमेयस्य तस्माद्युध्यस्व भारत। य एनं वेति हन्तारं यश्चैनं मन्यते हतम् उभौ तो न विजानीतो नायं हन्ति न हन्यते। न जायते म्रियते वा कदाचित् न्यायं भूत्वा भवातवाना भूयः अचो नित्यं शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे। वेदा विनाशिनं नित्यं य एनमजमव्ययं कथं स पुरुषः पार्थ खं घातयति हन्तिकम्। वासांसि जीर्णानि यथा विहाय नवानि गृह्णानि नरोपराणि तथा शरीराणि विहाय जीर्णान् अन्यानि संयाति नवानि देहि। नैनं चिन्दति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोयति मारुतः। अच्छेद्योऽयम् अद्याह्योऽयम् अक्लेद्योऽहम् अशोष्य एव च नित्यः सर्वगतस्थाणुर् अचलोऽयं सनातनः। अव्यक्तोऽयम् अचिन्त्योऽयम् अविकार्योऽयम् उच्यते। तस्मादेवं विद्वत्तैनं नानुशोचितुमर्हसि। अत चैनं नित्यजातं नित्यं वा मनस्येऽमृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि। जातस्य हि ध्रुवोऽमृतं ध्रुवं जन्ममृतस्य च तस्मात् परिहार्येऽर्थे न त्वं शोचितुमर्हसि। अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत
अव्यक्तनिधनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेन माश्चर्यवदति तथैव चान्यः आश्चर्यवश्चैर्यनमन्य शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित् देहि नित्यमवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्म्याधीयुद्धाश्चेयोन्यत् क्षत्रियस्य न विद्यते यदृच्छाचोपपन्नं स्वर्गद्वारमपावृतं सुखिनः क्षत्रिया पार्थ लभन्ते युद्धमीदृशम् अत चेत्त्वमिदं धर्म्यं संग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम् संभावितस्य च कीर्तिम् अमरणादते रक्षते भयाद्रणादु परतं मत्स्यन्ते त्वां महारथाः येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम् अवाप्यवादं शबुहून् वदिष्यन्ति तवाहिताः निदन्तस्तव सामर्थ्यं ततो दुःखतरतु किम् हतो वा व्याप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैनं पापमवाप्स्यसि येषा ते विहिता सांख्ये बुद्धिर्योगे त्रिमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहाभिकर्मनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महत् भयात् व्यवसायात्मिका बुद्धिरेकेह कुरु नन्दन बहुशाखा ह्यनन्ताश्च बुद्धियो व्यवसायिनाम् यामिमां पुष्टितां वाचं प्रवदन्त्यविपिश्चितः वेदवादरता पार्थ नान्यदस्तीति आत्मप्रदां क्रियाविशेषबहुलां भोगर्यं प्रति भोगैश्वर्यप्रस्ताक्तानां तया पहकृतचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्यविषया वेदा निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावानर्थ उदपाने सर्वतः सम्प्लुतोदिते तवान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूर्मा ते संगोस्त्वकर्मणि योगस्थ कुरु कर्माणि संगं त्यक्त्वा धनञ्जय सिद्ध्यः सिद्धो समो भूत्वा समत्वं योग उच्यते दूरेण ह्यवरं कर्म बुद्धियोगात् धनञ्जय बुद्धौ शरणमन्विच्छ कृपणाफलहेतवः बुद्धियुक्तो जहातीह उभे सुकृतं दुष्कृते
तस्माद्योगाय युज्यस्व योगकर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धुविनिर्मुक्ताः पदं गच्छन्तनामयम् यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं श्रोत्रव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धिस्तदा योगमवाप्स्यसि। अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्थस्य केशव स्थितधी किं प्रभाषेत किमासीत व्रजेत किम्। श्रीभगवानुवाच प्रजाहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते। दुःखेष्वनुद्विग्नमनः सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते। यः सर्वताभिस्नेहस्तत्तत् प्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता। यदा संहरते चायं कुर्मोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता। विषया विनिर्वर्तन्ते निराहारस्य देहिनः रसवर्ज्यं रसोऽप्यस्य परं दृष्ट्वा निवर्तते। यततो ह्यपि कौन्तेय पुरुषस्य परविपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभौ मनः तानि सर्वाणि संयम्य युक्त आसीत मत्परः। वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता। ध्यायतो विषयान् पुंसः संगस्थेषोपजायते संगात् संजायते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रमांशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति। रागद्वेषवियुक्तैस्तु विषयानिन्द्रियैश्वरन् आत्मवश्यै विधेयात्मा प्रसादमधिगच्छति। प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्याशु बुद्धि प्रयत्तिष्ठते। नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिरशान्तस्य कुतु सुखम्। इन्द्रियाणां हि चरतां यस्मनोऽनुविधीयते तदस्य हरति प्रज्ञां वायुर्नावविमांभसि। तस्यादस्य महाबाहो निगृहीतानि सर्वशः ऐन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता। या निशा सर्वभूतानां तस्यां जागर्ति संयमी। यस्यां जाग्रति भूतानि सा निशा पश्यतो मुनेः। आपूर्यमाणामचलप्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी। विहाय कामान् यः सर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति।
येषां ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमुह्यति स्थित्वां सामन्त्यकालेऽपि ब्रह्मनिर्वाणमृच्छति। ॐ तत्सदितो श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां श्रीकृष्णार्जुनसंवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। ॐ श्रीकृष्णार्पणमस्तु। हरे हरे कृष्ण कृष्ण हरे कृष्ण हरे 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 राम राम हरे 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 राम कृष्ण हरे राम हरे राम हरे राम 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 हरे राम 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 हरे हरे। Yes, Shantala Mataji, please unmute. ಹರೇ ಕೃಷ್ಣ ಮಾತಾಜಿ. ಹರೇ ಕೃಷ್ಣ. ವಿಡಿಯೋ ಆನ್ ಮಾಡ್ತೀರಾ? ಮಾಡ್ತೀನಿ ಮಾತಾಜಿ. ಇದು ಇಂಟರ್ನೆಟ್ ಸ್ವಲ್ಪ ಸ್ಲೋ ಇರುತ್ತೆ ಅವಾಗ ಅದಕ್ಕೆ ಮಾತಾಜಿ. ಟ್ರೈ ಮಾಡಿ. ಓಕೆ ಮಾತಾಜಿ. ಓಂ ಶ್ರೀ ಕೃಷ್ಣ ಪರಮಾತ್ಮನೇ ನಮಃ. ಅಥ ತೃತೀಯೋಧ್ಯಾಯಃ ಕರ್ಮಯೋಗಃ. ಅರ್ಜುನ ಉವಾಚ ಜಾಯಸಿ ಚೇತ್ ಕರ್ಮಣಸ್ತೆ ಮತಾ ಬುದ್ಧಿರ್ಜನಾರ್ದನ ತತ್ ಕಿಂ ಕರ್ಮಣಿ ಘೋರೆ ಮಾಂ ನಿಯೋಜಯಸಿ ಕೇಶವ. ವ್ಯಾಮಿಶ್ರೇಣೇವ ವಾಕ್ಯೇನ ಬುದ್ಧಿಂ ಮೋಹಾಯಸೀವ ಮೇ ತದೇಕಂ ವದ ನಿಶ್ಚಿತ್ಯ ಯೇನ ಶ್ರೇಯೋಹಮಾಪ್ನುಯಾಂ. ಶ್ರೀ ಭಗವಾನುವಾಚ ಲೋಕೆ ಅಸ್ಮಿನ್ ದ್ವಿವಿಧಾ ನಿಷ್ಠಾ ಪುರಾ ಪ್ರೋಕ್ತಾ ಮಯಾ ನಘ. ಜ್ಞಾನಯೋಗೇನ ಸಾಂಖ್ಯಾನಾಂ ಕರ್ಮಯೋಗೇನ ಯೋಗಿನಾಂ. ನ ಕರ್ಮಣಮನಾರಂಭಾತ್ ನೈಷ್ಕರ್ಮ್ಯಂ ಪುರುಷೋಶ್ನುತೆ ನ ಚ ಸನ್ಯಸ್ಯ ಸನಾದೇವ ಸಿದ್ಧಿಂ ಸಮಧಿಗಚ್ಚತಿ. ನ ಹಿ ಕಶ್ಚಿತ್ ಕ್ಷಣಮಪಿ ಜಾತು ತಿಷ್ಠತ್ಯ. ಮಾತಾಜಿ, ನಿಮ್ಮ ವಾಯ್ಸ್ ತುಂಬಾ ಲೋ ಇದೆ, ಸ್ವಲ್ಪ ಸರಿಯಾಗಿ ಇದ್ ಮಾಡಿ. ಆಡಿಯೋ ತುಂಬಾ ಕಡಿಮೆ ಇದೆ. ಓಕೆ ಚೆಕ್ ಮಾಡಿ, ಆಡಿಯೋ ಕೇಳಿಸ್ತಾ ಇಲ್ಲ ಸರಿಯಾಗಿ. ಈಗ ಕೇಳಿಸ್ತಾ ಇದೆಯಾ ಮಾತಾಜಿ? ಹಾ, ಜೋರಾಗಿ ಹೇಳಿ ಸ್ವಲ್ಪ. ಓಕೆ ಮಾತಾಜಿ. ನ ಹಿ ಕಶ್ಚಿತ್ ಕ್ಷಣಮಪಿ ಜಾತು ತಿಷ್ಠತ್ಯ ಕರ್ಮ ಕೃತ್ ಕಾರ್ಯತೆ ಹ್ಯವಶಃ ಕರ್ಮ ಸರ್ವಃ ಪ್ರಕೃತಿರ್ಜೈರ್ಗುಣೈಃ. ಕರ್ಮೇಂದ್ರಿಯಾಣಿ ಸಂಯಮ್ಯ ಯ ಆಸ್ತೆ ಮನಸಾ ಸ್ಮರನ್ ಇಂದ್ರಿಯಾರ್ಥಾನ್ ವಿಮೂಢಾತ್ಮ ಮಿಥ್ಯಾಚಾರಃ ಸ ಉಚ್ಯತೆ. ಯಸ್ತ್ವಿಂದ್ರಿಯಾಣಿ ಮನಸಾ ನಿಯಮ್ಯಾರಭತೇರ್ಜುನ ಕರ್ಮೇಂದ್ರಿಯೈಃ ಕರ್ಮಯೋಗಂ ಆಸಕ್ತಃ ಸ ವಿಶಿಷ್ಯತೆ. ನಿಯತಂ ಕುರು ಕರ್ಮತ್ವಂ ಕರ್ಮ ಜ್ಯಾಯೋ ಹ್ಯಕರ್ಮಣಃ ಶರೀರಯಾತ್ರಾಪಿ ಚಾತೆ ನ ಪ್ರಸಿದ್ಧೇದ ಕರ್ಮಣಃ. ಯಜ್ಞಾರ್ಥಾತ್ ಕರ್ಮಣೋ ಅನ್ಯತ್ರ ಲೋಕೋಯಂ ಕರ್ಮ ಬಂಧನಃ ತದರ್ಥಂ ಕರ್ಮ ಕೌಂತೆಯ ಮುಕ್ತ ಸಂಗಃ ಸಮಾಚರ. ಸಹ ಯಾಜ್ಞಃ ಪ್ರಜಾಃ ಸೃಷ್ಟ್ವಾ ಪುರೋವಾಚ ಪ್ರಜಾಪತಿಃ ಅನೇನ ಪ್ರಸವಿಷ್ಯದ್ವಂ ಏಷ ವೋಸ್ತ್ವಿಷ್ಠ ಕಾಮಧೋ. ದೇವಾನ್ ಭಾವಯತಾನೇನ ತೇ ದೇವಾ ಭಾವಯಂತು ವಃ ಪರಸ್ಪರಂ ಭಾವಯಂತಃ ಶ್ರೇಯಃ ಪರಮವ್ಯಾಪ್ಸತಃ. ಇಷ್ಟಾನ್ ಭೋಗಾನ್ ಹಿ ವೋ ದೇವಾ ದಾಸ್ಯಂತೆ ಯಜ್ಞಭಾವಿತಾಃ ತೈರ್ದತ್ತಾನ ಪ್ರದಾಯೈಭ್ಯೋ ಯೋ ಭುಂಕ್ತೇಸ್ತೇನ ಏವ ಸಹ. ಇನ್ನು ಸ್ವಲ್ಪ ಜೋರಾಗಿ ಹೇಳ್ಬೇಕು, ನಿಮ್ಗೆ ಸರಿಯಾಗಿ ಬರ್ತಾ ಇಲ್ಲ ವಾಲ್ಯೂಮ್. ಓಕೆ ಮಾತಾಜಿ. ಯಜ್ಞಶಿಷ್ಟಾಶಿನಃ ಸಂತೋ ಮುಚ್ಯಂತೆ ಸರ್ವ ಕಿಲ್ಬಿಷೈಃ ಭುಂಜತೆ ತೇ ತ್ವಘಂ ಪಾಪಾಃ ಯೇ ಪಂಚಾತ್ಯಾತ್ಮಕಾರಣಾತ್. ಅನ್ನಾದ್ ಭವಂತಿ ಭೂತಾನಿ ಪರ್ಜನ್ಯಾದನ್ನ ಸಂಭವಃ ಯಜ್ಞಾದ್ ಭವತಿ ಪರ್ಜನ್ಯೋ ಯಜ್ಞಃ ಕರ್ಮ ಸಮುದ್ಭವಃ. ಕರ್ಮ ಬ್ರಹ್ಮೋದ್ಭವಂ ವಿದ್ಧಿ ಬ್ರಹ್ಮಾಕ್ಷರ ಸಮುದ್ರವಂ ತಸ್ಮಾತ್ ಸರ್ವಗತಂ ಬ್ರಹ್ಮ ನಿತ್ಯಂ ಯಜ್ಞೆ ಪ್ರತಿಷ್ಠಿತಂ. ಏವಂ ಪ್ರವರ್ತಿತಂ ಚಕ್ರಂ ನಾನುವರ್ತಯತಿ ಹಯಃ ಅಘಾಯರೀಂದ್ರಯ ರಾಮೋ ಮೋಘಂ ಪಾರ್ಥ ಸ ಜೀವತಿ. ಯಸ್ತ್ವಾತ್ಮರತಿರೇವ ಸ್ಯಾತ್ ಆತ್ಮತೃಪ್ತಶ್ಚ ಮಾನವಃ
आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते। नैव तस्य कृतेनार्थो नाकृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः। तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पूरुषः। कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि। यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते। न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि। यदि ह्यहं न वर्तेयं जातु कर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। उत्सीदेयरि मे लोकाः न कुर्यां कर्म चेदहं शङ्करस्य च कर्ता स्याम् उपहन्यामि महाप्रजाः। सक्ताः कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्वांस्तथा सक्तः चिकीर्षुर्लोकसङ्ग्रहम्। न बुद्धिभेदं जनयेत् अज्ञानं कर्मसङ्गिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन्। प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कार विमूढात्मा कर्ताहमिति मन्यते। तत्त्ववित्तु महाबाहो गुणकर्मण विभागयोः गुणागुणेषु वर्तन्ते इति मत्वा न संगते। प्रकृतेर्गुणसम्माढाः सज्जन्ते गुणकर्मसु तान् कृत्स्नविदो मन्दान् कृत्स्नविन्ना विचालयेत्। मयि सर्वाणि कर्माणि सन्न्यास्याध्यात्मचेतसा निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः। ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो अनसूयन्तो मुच्यन्ते तेऽपि कर्मभिः। ये त्वेतदभ्यसूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढांस्तान् विद्धि नष्टान चेतसः। सदृशं चेष्टते स्वस्याः प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति। इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्न वशमागच्छेत् तौ ह्यस्या परिपन्थिनौ। श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः। अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पूरुषः अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः। श्रीभगवानुवाच काम एष क्रोध एष रजो गुणसमुद्भवः महाशनो महापाप्मा विद्येनामिह वैरिणम्। धूमेनाव्रियते वह्निः यथार्दर्शो मलेन च यथोल्बेनावृतो गर्भः तथा तेनेदमावृतम्। आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन च। इन्द्रियाणि मनोबुद्धिः अस्याधिष्ठानमुच्यते एतैर्विमोहयत्येषः ज्ञानमावृत्य देहिनम्। तस्मात् त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभ पाप्मानं प्रजहीहेनं
ज्ञानविज्ञाननाशनम् इन्द्रियाणि परण्याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धेः परतस्तु सः एवं बुद्धे परं बुद्ध्वा संस्तभ्यात्मनमात्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम् ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः। Hare हरे Krishna, कृष्णा कृष्ण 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 हरे हरे राम राम हरे राम हरे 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 राम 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 हरे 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 कृष्णा कृष्ण हरे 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 राम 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 हरे राम हरे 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 कृष्ण हरे राम Yes, Deepthi, please unmute. हरे कृष्ण। Hare Krishna. ओम नमो भगवते वासुदेवाय। ओम नमो No need to भगवते say that, Mataji. वासुदेवाय। You can ओम start. नमो भगवते वासुदेवाय। Mataji, अथ Hare Krishna. चतुर्थो अध्याय। Directly start, Mataji. हरे Directly start, Mataji. No need of saying Om ओके Namo ओके Vasudevaya because we ओके said it ओके at ओके the beginning, माताजी। right, Mataji? Okay. ओके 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 ओके। श्री भगवान उवाच इमं विवस्वते योगं प्रोक्तवानहम् अव्ययम् विवस्वानमनिब्राह मनः इक्ष्वाके अब्रवीत् एवं परम्परा प्राप्तिम् इमं राजर्षयो विदुः सकालिनेह महता योगे नष्टः परन्तप स एवायं मया तेद्य योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं ह्येतत् उत्तमम् अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयां त्वमादौ प्रोक्तवान् इति श्री भगवान उवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नेति मामेति सोऽर्जुन वीतरागभयक्रोधा मन्मया मामुपाश्रिता बहवो ज्ञानतमसा पूता मद्भावमागताः ये यथा मां प्रपद्यन्ते तथैव भजाम्यहं मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वशः काङ्क्षतः कर्मणां सिद्धं यजन्तः इह देवता क्षिप्रं हि मानसे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यमया सृष्टं गुणकर्म विभागशः तस्य कर्तारम् अपि मां विद्य कर्तारम् अव्ययम् न मां कर्माणि लिपन्ति न मे कर्मफले स्पृहा इति मां योऽभिजानाति कर्मभिर्न बध्यते
एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मेव तस्मात् त्वं पूर्वे पूर्वतरं कृतं किं कर्मेति कवयोऽप्यत्र मोहिताः तते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात् कर्मणो यपि बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः कर्मण्यकर्म यः पश्येद् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृत्स्नकर्म कृत यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितं बुधाः त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यतचित्तात्मा त्यक्त्वा सर्वपरिग्रह शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषं यतच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समः सिद्धावसिद्धो च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महवि ब्रह्माग्नो ब्रह्मणाहुतं ब्रह्मेव तेन गन्तव्य ब्रह्मकर्म समाधिनां देवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञं यज्ञेनेवोपजुह्वति श्रोत्रादीनीन्द्रियाण्यन्ये संयमाग्निषु जुह्वति शब्दादीन् विषयान् अन्ये इन्द्रियाग्निषु जुह्वति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञास्तपो यज्ञः योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च यततयः संसितव्रता अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणा अपरे नियताहारा प्राणान् प्राणेषु जुह्वति सर्वेऽप्येते यज्ञविदो यज्ञशापितकल्मषा यज्ञशिष्टामृतभुजः यान्ति ब्रह्म सनातनं नायं लोकस्य यज्ञस्य कृतोऽन्यः कुरुशतम् एवं बहुविधा यज्ञा वितता ब्राह्मणो मुखे कर्मजा विद्धि तान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे तद्वि श्रेयान् द्रव्यमयान् यज्ञान् ज्ञानयज्ञः परन्तप सर्वं कर्माखलिं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतान्यशेषाणि दक्ष्यस्यात्मन्यथो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृतमः सर्वं ज्ञानफलेनैव वृजिनं सन्तरिष्यसि यथा एन्धांसि समिधोऽग्निः
भस्मसात् कुरुते अर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते ततः स्वयं योगसंसिद्धिः कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति यज्ञः च अश्रद्धावानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परः न सुखं संशयात्मनः योगसन्न्यस्तकर्माणं ज्ञानसच्चिन्न संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्मात् ज्ञानसम्भूतं रस्थं ज्ञानशीनात्मनः चित्त्वेनं संशयं योगम् आतिष्ठोत्तिष्ठ भारत। ओम तत्सत इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे कर्म ज्ञान कर्म संन्यास योगो नाम चतुर्थो अध्यायः। श्री हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे कृष्णा हरे कृष्णा हरे राम राम हरे हरे राम हरे Yes, Deval chapter 5. Yes, please unmute. Yes. Hare Krishna. अथ पंचमोऽध्यायः अर्जुनोवाच सन्न्यासं कर्मणां कृष्ण पुनर्योगं च शंससि यच्छ्रेय एतयोरेकं तन्मे ब्रूहि सुनिश्चितं। श्रीभगवानुवाच सन्न्यास कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्म सन्न्यासात् कर्मयोगो विशिष्यते। नेयस नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। सांख्ययोगौ पृथक् बालाः प्रवदन्ति न पण्डिताः एकम् अप्यास्थितः सम्यक् उभयोर्विन्दते फलम् यत्साङ्ख्ये प्राप्यते स्थानं तद्योगैरपि गम्यते। एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति सन्न्यासस्तु महाबाहो दुःखम् आप्तुम् अयोगतः। योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा भूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्याधाय कर्माणि संगं त्यक्त्वा करोति यः लिप्यतेन स पापेन पद्मपत्रम् इवाम्भसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति संगं त्यक्त्वात्मशुद्धये युक्तकर्म फलं त्यक्त्वा शान्तिम् आप्नोति नैष्ठिकीम् अयुक्तकामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा
सन्न्यस्यास्ते सुखं वाशी नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते नादते कस्यचित् पापं न चैव सुकृतिं विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तु तदज्ञानं येषां नाशितम् आत्मनः तेषामादित्यवज्ञानं प्रकाशयति तत्परं तद्बुद्धयस्तदात्मानः तन्निष्ठास्तत्परायणाः गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः विद्या विनयसम्पन्ने ब्राह्मणे गविहस्तिनि शुनि चैव श्वपाके च पंडिता समदर्शिनाः इहैव तेर्जितः सर्गः येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मान् ब्रह्मणि ते स्थिताः न पश्येत् प्रियं प्राप्य नोद्विजेत् प्राप्य चाप्रियं स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः बाह्यस्पर्शेष्वसक्तात्मा विन्दत्यात्मानि यत्सुखं स ब्रह्म योगयुक्तात्मा सुखम् अक्षयमाश्नुते ये हि संस्पर्शजा भोगा दुःखयोनय एव ते आद्यन्तवन्त कौन्तेय न तेषु रमते बुधः शक्नोति हैव यः सोढुं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं स युक्त स सुखी नरः योऽन्त सुखोऽन्तरारामः तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः छिन्नद्वैधायतात्मानः सर्वभूतहिते रताः कामक्रोधविमुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां स्पर्शन् कृत्वा बहिर्बाह्यांश्चक्षुश्चैवान्तरे भ्रुवोः प्राणपानौ समकृत्वा नाशाभ्यन्तरचारिणौ यतेन्द्रियमनोबुद्धिः मुनिर्मोक्षपरायणः विगतेच्छाभयक्रोधः य सदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे हरे कृष्णा कृष्ण कृष्ण हरे कृष्ण हरे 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 राम हरे राम हरे हरे राम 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 हरे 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 कृष्ण हरे कृष्णा हरे कृष्ण राम हरे राम हरे हरे राम राम हरे राम हरे राम हरे राम कृष्णा राम हरे हरे कृष्णा हरे हरे Hare कृष्ण Krishna, राम हरे राम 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 हरे Rama Rama Hare. Yes, chapter 6, Sandhu Subramanya Prabhuji. Please unmute. Hare Krishna. हरे कृष्ण। Yes. अथ षष्ठोऽध्यायः आत्मसंयमयोगः। ओके माताजी वाइस? Yes, okay. श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्चक्रियः यं सन्न्यासमिति प्राहुः योगं तं विद्धि पाण्डव न ह्यसन्न्यस्तसङ्कल्पो योगी भवति कश्चन आरुरुक्षोर्मने योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते यदा हीनेन्द्रियार्थेषु न कर्मस्वनुसृज्यते सर्वसङ्कल्पसन्न्यासी योगारूढस्त्वजुच्यते
उद्धारेदात्मनात्मानं नात्मानामवसादयेत् आत्मैव ह्येन बन्धुः आत्मैमरिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनेत्यैवात्मानजीतः अनात्मनस्तु शत्रुत्वे वर्तेव तत्त्वैव शत्रुवत् जीतात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णो सुखदुःखेषु तथा मानापमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टो अश्मकाञ्चनः सुहृतमित्र उदासीना मध्यस्थद्वेषबन्धुषु साधुस्मृति च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जीते सततम् आत्मानं रहसि स्थितः एकाकी यतचित्तात्मा निराशीर परिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिरमासनम् आत्मनः नात्युच्चित्तं नातिनीचं चैलाजीना कुशोत्तरम् तैत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यसने युञ्जत् योगमात्मातु युजुषे समं कायो शिरोग्रीवं धारयन्नाचलं स्थिरः सम्पृक्षे नासिकाग्रं स्वं देशज्ञनलोकयान् प्रशान्तात्मा विगतभिः ब्रह्मचारिव्रते स्थितः मनः संयम्यो मुच्चितो युक्ता आसीत मत्परः योजन्नैवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाण परमां मतसंस्थापयिच्छति नात्यश्रद्धस्तु योक्तोऽस्ति न चैकात्मनस्तुतः न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहार विहारस्य युक्ता चेतस्य कर्मसु युक्तस्वप्नत्वबोधस्य योगो भवति दुःखः यदा विनेतं चित्तम् आत्मानैवावतिष्ठते निःस्पृहृतं सर्वकाम्यभ्यां युक्ता उच्यते तदा यथा दीपो निमातस्थो निङ्गन्ते सोपमा स्मृता योगिनो यतचित्तस्य यञ्जन्तो योगमात्मनः यत्रो परमात्मे चित्तं निरुद्धं योगसेवया यत्र जैवात्मनात्मानं पश्यन्यन्तानि तुष्यति सुखमत्यन्तिकं यद्दत् बुद्धिग्राह्यः मतेन्द्रियं वेत्ति यत्र न दैवायां स्थितश्चलति तत्कुतः यं लब्धो चापरं लाभं मन्यते अधिकतुतः यस्मिन् स्थितो न दुःखेन गुरुणापि विचालते तं विद्यान् दुःखसंयोगः योगं योगसंज्ञितं स निश्चयेन युज्यव्यो योगो निर्विणचेतसा संकल्पा प्रभवान् कामान् त्यक्ता सर्वान् शेषतः मनसैवेन्द्रियाग्रामं विनियम्य समात्ततः शनैः शनैः परमेत् बुद्ध्या धृति गृहीतया आत्मसंस्था मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो यतो निश्चरति मनसञ्चलमस्थिरं ततस्थितं नियम्योत आत्मैनया वशं नयेत् प्रशांत मनसे हैना योगिना सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतो कल्मषम् युञ्जन् एवं सदात्मानं योगे विगतकल्मषः सुखेन ब्रह्म संस्पृशः अत्यन्तं सुखमेष्मृते सर्वभूतस्थितमात्मानं
सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वार्था सर्वदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजन्ते कुत्वा मास्थितः सर्वार्था वर्तमानोऽपि स योगी मयि वर्तते आत्मोपन्नेन सर्वार्था समं पश्यति योर्जना सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्थयोक्तः सम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वं स्थितं स्थिरं चञ्चलं हि मनः कृष्ण ममाति बलवदृढं तस्याहं निग्रहं मन्ये वायुरेव सुदुषितम् श्री भगवान् उवाच असंशयं महाबाहो मनो दुर्विघं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते असंज्ञात योगो दुष्कृता इति मे मतिः पश्चातात्मान तु यथा शक्त्योगाप्तो मुपायतः अर्जुन उवाच अयाति हि श्रद्धयोपेतो योगश्चलितमानसः अप्राप्य योग संसिद्धिं कां गतिं कृष्ण गच्छति कच्छिन्नो भयविपृष्टः छिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मेण पति एतन्मे संशय कृष्ण चित्तो शेषतः त्वदन्याः संशयत्वस्य चित्तानो पद्यते श्री भगवान् उवाच भारता नैहैव नामुत्रा विनाशस्तस्य विद्यते नहि कल्याणकृत कज्चित् दुर्गतिं तत गच्छति प्राप्य पुण्यकृतं लोकान् उषित्वा शाश्वती समाः शोचिनां श्रीमतं गेहे योगभ्रष्टो विचायते अथवा योगी नामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदि दुषम् तत्र बुद्धि संयोगं लभते पौरोधैहिकं यतते च ततो भूयं सिद्धौ कुरु नन्दन पूर्वभ्यासेन तैनेव वीरति हैव शोपि सम्मः जिज्ञासुरपि योगस्य शब्दा ब्रह्मति वर्तते प्रयद्रनस्तो योगी संसृष्ट किल्बिषः अनेक जन्म संसिद्धः ततो याति परां गतिं तपस्वीभ्योऽधिको योगी ज्ञानिभ्योऽपि मोदितः कर्मभ्युज्जतिदेको योगी तस्माद् योगी भावार्जुन योगिनामपि सर्वेषां मद्गतिनातरात्मना श्रद्धावान् भजते यो मां स मे युक्ता तं मदातः ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्री कृष्णार्जुन संवादे आत्मसंयम योगो नाम षष्ठोऽध्यायः। हरे कृष्णा कृष्ण हरे हरे कृष्ण कृष्ण हरे राम कृष्ण राम कृष्ण राम हरे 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 राम हरे राम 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 हरे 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 कृष्ण हरे कृष्ण राम कृष्ण राम हरे राम हरे हरे राम। Yes, Kothai, chapter 7. Hare Krishna. Hare Krishna. Can you please on your video? Yes, Mataji.
Start, Mataji. Unable to access camera, it's coming. Okay. Om Shri Krishna Paramatmane Namaha. Atha Sabdamodhyayah. Shri Bhagavan Uvacha. Maya Sakta Manapatha Yogam Yunjan Madashrayah. Ashaushayam Samagram Mam Yata Jnasyasi Tachruno. Jnanam Teham Savijnanam Idam Bhakshyamya Sheshatah. Yajñātva neha bhūyonyaj ज्ञातव्यम् अवशिष्यते युञ्ज मनुष्याणां सहस्रेषु कश्चित् यतति सिद्धये यततामपि सिद्धानां कश्चिन् मां वेत्ति तत्त्वतः भूमिरापो नलो वायुः खं मनो बुद्धिरेव च अहंकार इति यं मे भिन्ना प्रकृतिरष्टधा अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे परां जीवभूतान् महाबाहो ययेदन्धार्यते जगत् एतत् योनीनि भूतानि सर्वाणीत्युपधारय अहं कृत्स्नस्य जगतः प्रभव प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽहमभ्यसुः कौन्तेय प्रभास्मि शशिसूर्ययोः प्रणव सर्ववेदेषु शब्दखे पौरुषनृषु पुण्यो गन्धपृथिव्यां च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजविनामहम् बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ ये चैव सात्विका भावा राजसास्तामशाश्च ये मत्त ये वेत्ति तान् विद्धि न त्वहन्तेषु ते मयि त्रिभिर्गुणमयैर्भावैर्येभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्य परमव्ययम् दैवी ह्येषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृतिनो मूढां प्रपद्यन्ते नराधमाः मायया ब्रह्महृज्ञान आसुरं भावमाश्रिताः चतुर्विधा भजन्ते मां जना सुकृतिनोऽर्जुन आतो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ तेषान्यानि नित्ययुक्त येग भक्तिर्विशिष्यते प्रियो हि ज्ञानिनो यत्थम् अहं स च मम प्रियः उदारा सर्व एवैते ज्ञानी त्वात्मैव मे मतम् आस्तितः स हि युक्तात्मा मामेवानुत्तमां गतिम् बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति समहात्मा सुदुर्लभः कामैस्तैस्तैर्हृतज्ञानाः प्रपद्यन्तेऽन्यदेवताः तं तं नियममास्ताय प्रकृत्या नियता स्वया यो यो यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्रद्धां तामेव विदधाम्यहम् सतया श्रद्धया युक्तस्तस्याराधनमीहते लभते च ततः कामान् मयैव विहितान् हितान् अन्तवत्तु फलं तेषां तदभवद्यल्पमेधसाम्
देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते माम बुद्धयः परं भावमजानन्तो ममाव्ययमनुत्तमम् नाहं प्रकाश सर्वस्य योगमाया समावृतः मूढो यन्नाभिजानाति लोको मामजमव्ययम् वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्यानि च भूतानि मां तु वेद न कश्चन इच्छा द्वेष समुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां द्वन्द्वगतं पापैः जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः जरामरणमोक्षाय मामाश्रित्य यदन्ति ये ते ब्रह्म तद्विदुः कृत्स्नम् अध्यात्मं कर्म चाखिलम् साधिभूतादिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्री कृष्णार्जुन संवादे ज्ञान विज्ञान योगो नाम सप्तमोऽध्यायः। हरे राम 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 हरे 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 कृष्ण हरे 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 राम राम हरे राम हरे कृष्ण हरे कृष्ण हरे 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 राम हरे राम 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 हरे हरे राम हरे राम राम। Yes, Mallika Mataji, please unmute and start. हरे कृष्ण माताजी। Hare Krishna. हरे कृष्ण माताजी। Hare Krishna. ओम कृष्ण परमात्मने नमः। अक्षर ब्रह्म योग अष्टमोऽध्यायः। अर्जुन उवाच किं तत् ब्रह्म किम् अध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं स किं प्रोक्तम् अधिदैवं किम् उच्यते अधियज्ञकदं तत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले सकतं ज्ञेयोऽसि नियतात्मभिः। श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरो विसर्गकर्म संहितः अधिभूतं शरो भाव पुरुषस्यादिदैवतम् अधियज्ञोऽहम् एवात्र देहो देहप्रदाम्बर अन्धकाले च माम् एव स्मरन् मुक्त्वा कलेवरं यः प्रयाति समद्भावं याति नास्त्यत्र संशयः यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तं तं ये वैदि कौन्तेय सदा तत्भावभाविदः तस्मात् सर्वेषु कालेषु मामनुस्मरयुत्यस मय्यभिदं मनो बुद्धिर्मां ये वैश्यसि असंशयः अभ्यासयोगयुक्तेन सेदसा नान्यकामिना परमं पुरुषं दिव्यं याति पार्थानुसिन्दयन् कविं प्राणं मनुषासितारम् अनोरणीयां समनुस्मरेयत्यः सर्वस्य दातारमचिन्त्यरूपम् आदित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसालनेने भक्त्या युक्तो योगफलेन चैव ध्रुवोर्मध्ये प्राणम् आवेश्य सम्यक् सदं परं पुरुषं वैदि दिव्यम्
यत्तक्षरं वेदवित्तो वदन्ति विशन्ति यद्यदयो विदराः यच्चिन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं शङ्करहेन प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोहृदि नृत्य स मूर्धन्यादायात्मनः प्राणम् आसिदो योगधारणाम् ॐ इति एकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयादिद्यजन् देहं स याति परमां गतिम् अनन्यसेता सततं यो मां स्मरति नित्यशः तस्याहं सुलभपात नित्ययुक्तस्य योगिनः उपेत्य पुनर्जन्म दुःखालयं शाश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परमां गतः आब्रह्मभुवनाल्लोका पुनरावर्तिनोऽर्जुन माम् उपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अहरत् ब्रह्मणो विदुः रात्रिं युगसहस्रान्तं देहो रात्रविदो जनः अव्यक्ताद्व्यक्तयः सर्वा प्रवन्ति अहरागमे रात्रै आहमे प्रलीयन्ते तत्रैवाव्यक्तसंहरे भूतक्रामसयेवायं भूत्वा भूत्वा प्रलीयते रात्रै आहमे अवशपात प्रभवत्यहरागमे परस्दस्मातु भावोऽन्य व्यक्तो व्यक्ता सनातनः यस्य सर्वेषु भूतेषु नश्यसु न विनश्यति अव्यक्तोऽक्षर इति युक्तः परमां गतिं यं प्राप्य न निवर्तन्ते तत्ताम परमं मम पुरुषस परपार्थ भक्तया लब्धस्तु अनन्ययां यस्यां तस्तानि भूतानि येन सर्वं इदं तदं यत्र काले तु अनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि परदर्शभ अग्निज्योतिः शुक्ल षण्मासा उत्तरायणं तत्र प्रयादा गच्छन्ति ब्रह्मविदो जनः धूमो रात्रिस्तदा कृष्ण षण्मासा दक्षिणायनं तत्र सान्द्रमसं ज्योति यो हि प्राप्य निवर्तते शुक्लकृष्णो गदिह्यते जगतः शाश्वते मदे एकया याति अनावृत्तिम् अन्यया वर्तते पुनः नैदे श्रुति पार्थ जानन् यो हि मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत्पुण्यबलं प्रतिष्ठम् अद्येति तत्सर्वमिदं विदित्वा यो हि परं स्थाणौ वैदि शास्त्रम् ओम तत्सत्ति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अक्षर ब्रह्म योग नामो अष्टमोऽध्यायः हरे कृष्ण हरे कृष्ण कृष्ण हरे हरे राम हरे राम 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 हरे हरे राम हरे हरे ಎಸ್ ವಿಜಯಲಕ್ಷ್ಮಿ ಮಾತಾಜಿ ಅನ್ಮ್ಯೂಟ್ ಮಾಡಿ ವಿಜಯಲಕ್ಷ್ಮಿ ಮಾತಾಜಿ ವಿಜಯಲಕ್ಷ್ಮಿ ಸುಂದರಮೂರ್ತಿ ಸ್ಟಾರ್ಟ್ ಮಾಡಿ ಓಂ ಶ್ರೀ ಕೃಷ್ಣ ಪರಬ್ರಹ್ಮಣೇ ನಮಃ ಶ್ರೀಮದ್ ಭಗವದ್ಗೀತಾ ಅಥ ನವಮೋऽಧ್ಯಾಯಃ ರಾಜವಿದ್ಯಾ ರಾಜಗುಹ್ಯ ಯೋಗಃ ಶ್ರೀ ಭಗವಾನುವಾಚ
इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे ज्ञानं विज्ञानसहितं यज्ञत्वा मोक्षसे शुभात् राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम् अश्रद्धादानः पुरुषाः धर्मस्यास्य परन्तप अप्राप्य मां निवर्तन्ते मृत्युसंसारवर्त्मनि मया ततमिदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि नाचाहं त्वेषवस्थितः न च मत्स्थानि भूतानि पश्य मे योगमैश्वरं भूतभृन्न च भूतस्थो ममात्मा भूतभावनः यथाकाशस्थितो नित्यं वायुः सर्वत्र गोमहान् तथा सर्वाणि भूतानि मत्स्थानि नित्युपधारय सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम् प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्नम् अवशं प्रकृतेर्वशात् न च मां तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीनम् असक्तं तेषु कर्मसु मयाध्यक्षेण प्रकृतिः सूयते सचराचरम् हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मां मूढाः मानुषीं तनुमाश्रितां परं भावमजानन्तो मम भूता महेश्वरं मोघशामोघकर्माणो मोघज्ञानविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः महात्मनस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः मनः सन्तश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतोमुखम् अहं कर्तुर्हं यज्ञः स्वदाहमहमौषधम् मन्त्रोऽहमहमेवाज्यम् अहमग्निरहं हुतं पितामहस्य जगतो माता दाता पितामहः वेद्यं पवित्रमोङ्कारः ऋक्सामयजुरेव च गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयस्थानं निदानं बीजमव्ययं तपाम्यहमहं हर्षं निगृह्णामृतं सृजामि च अमृतं चैव मृत्युश्च सदसच्छहमार्जुन त्रैविद्या मां सोमपाः पूता पापाः यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देव भोगान् ते तं भुक्त्वा स्वर्गलोकविशालम् क्षीणे पुण्ये मत्स्यलोकविशन्ति एवं त्रयी धर्ममनुप्रपन्नाः गतागतं कामकाम लभन्ते अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्
येऽप्यन्यदेवता भक्तः यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्ते विधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानाति न त्वेन तश्च वन्ति ते यान्ति देवता देवान् पितॄन् यान्ति पितृरताः भूतानि यान्ति भूतेज्यः यान्ति मद्याजिनोऽपिमान् पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्या प्रवृत्तम् अश्नामि प्रयतात्मनः यत्करोषि यदश्नासि यज्जुहोषि ददासि यत् तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम् शुभाशुभफलैरेवं मोक्षसे कर्मबन्धनैः संन्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि समोऽहं सर्वभूतेषु न मे द्वेष्यस्ति न प्रियः ये भजन्ते तु मां भक्त्या मयि तेषु चाप्यहम् अपि चेतस्सु दुराचारो भजते मामनन्यवत् साधुरेव समन्तव्यः सम्यक् व्यवस्थितो हि सः क्षिप्रं भवति धर्मात्मा शश्वश्चान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति मां हि पार्थ व्यपाश्रित्य येऽपि स्युः पापयोनयः स्त्रियो वैश्यस्तथा शूद्रः तेऽपि यान्ति परां गतिं किं पुनर्ब्रह्मणा पुण्यः भक्ता राजर्षयस्तथा अनित्यमसुखं लोकम् इमं प्राप्य भजस्व मां मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि युक्तैवम् आत्मानं मत्परायणः ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे राजविद्या राजगुह्य योगो नाम नवमोऽध्यायः। हरे हरे कृष्णा हरे कृष्णा कृष्ण हरे कृष्ण हरे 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 राम हरे राम हरे राम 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 हरे हरे कृष्णा कृष्ण राम हरे हरे Hare Krishna, requesting all the reciters, please stay till the end. So once your recitation is over, please don't leave the meeting. Please stay till the end, and after completing 18 chapter only, that would be better if you leave the meeting. Hare Krishna. Thank you. Yes. I can see some reciters, they are leaving the meeting immediately after recitation, their recitation. Please stay till the end. Yes, Prabhuji, Sundar Murthy Prabhuji, Hare Krishna. Unmute Madi. Yes. Hare Krishna Mataji. Start Madi. Om Sri Krishna Parabrahmane Namaha. Srimad Bhagavad Gita Atha Dasamodhyayah Vibhuti Yogaha. Sri Bhagavanu Vacha Bhuya Eva Mahabaho Shruname Paramam Vachaha Yatteham Priyamanaya Vakshami Hitakamyaya Name Viduk Suraganaha Prabhavam Namaharshayah Ahamadirkadevanam Maharshinam cha sarvasaha Yo Mamajamanadincha Veti Lokamaheshwaram Asammudaktamarteshu Sarvapapai pramuchyate Buddhir Jnana Sammohaha Kshama Satyam Damakshamaha Sukham Dukkham Bhavo Bhavo Bhayancha Bhayamevacha
अहिंसा समता तुष्टिः तपोदानं यशो यशः भवन्ति भावभूतानां मत्त एव पृथिग्विदाः महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाताः येषां लोक इमां प्रजाः एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः सोऽविकम्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभुवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः मच्चित्ता मदगत प्राणाः बोधयन्तः परस्परं कथयन्तः च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते तेषामेव अनुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थो ज्ञानदीपेन भास्वता अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवमजं विभुम् अहुस्त्वां ऋषयः सर्वे देवर्षि नारदस्तथा असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे सर्वमेतत् कृतं मन्ये यन्मनं वदसि केशव न हि ते भगवान् व्यक्तिं विदुर्देव न दानवाः स्वयमेवात्मनात्मानं वेत्ति त्वं पुरुषोत्तम भूतभावनभूतेश देवदेव जगत्पते वर्तुमहर्षशेषेण दिव्यात्मविभूतयः याभिर्विभूतिभिर्लोकान् इमां स्वां व्याप्य तिष्ठति कथं विद्यमहं योगिन् त्वां सदा परिचिन्तयन् केषु केशच भावेषु चिन्तोऽसि भगवान् मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम् श्रीभगवानुवाच अन्तते कथयिष्यामि दिव्यात्मविभूतयः प्रधान्यतः पुरुश्रेष्ठ नश्यन्तो विस्तरस्य मे अहमादित्यगुडाकेश सर्वभूतस्थयस्थितः अहमादित्यमध्यं च भूतानामान्त एव च आदित्यानामहं विष्णुः ज्योतिषां रविरंशुमान् मरीचिर्मरुतामस्मि नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेजो यक्षरक्षसां वसूनां पावकश्चास्मि मेरुः शिखरीणामहं पुरोदासं च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीनामहं स्कन्दः सरसामस्मि सागरः महर्षीणां भृगुरहं गिरामस्मि मक्षरं यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थः सर्ववृक्षाणां
देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैश्रव समस्वानां विद्धि मामृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानामहं वज्रं धेनूनामस्मि कामधुक् प्रजनच्चास्मि कन्दर्पः सर्पाणामस्मि वासुकिः अनन्तच्चास्मि नागानां वर्णो यदसामहम् पितॄणां मर्यामस्मि यमः समयतामहम् प्रह्लादच्चास्मि दैत्यानां कालः कलयतामहम् मृगाणां च मृगेन्द्रोऽहं वयनतेयाच्च पक्षीणां पवनः पवनतामस्मि रामः चक्रभृतामहम् जशूनां मकरच्चास्मि स्तोत्रासामस्मि जाह्नवी सर्गानामादिरन्तच्च मद्यं चैवाहमर्जुन अध्यात्मविद्यानां वादः प्रवदता वाक्षयः कालो दाताहं विश्वतो मुखः मृत्युः सर्वहरच्चाहम् उद्भवश्च भविष्यताम् कीर्ति श्रीवार्चनारीणां स्मृतिर्मेधा धृतिः क्षमा बृहस्सां तथा साम्नां गायत्री छन्दसामहं मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरः द्यूतं चलयतामस्मि तेजस्तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहम् वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनामप्यहं व्यासः कवीनामुशना कविः दण्डो दमयतामस्मि नीतिरस्मि जिगीषितां मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहम् यच्चापि सर्वभूतानां बीजं तदहमर्जुन नातदस्ति विना यत्स्यात् मया भूतं चराचरं नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष तुद्देशतः प्रोक्तो विभूतेर्विस्तरो मया यद्यद्विभूतिमत्तत्त्वं श्रीमद्धूर्जितमेव वा तत्तदेव गत्यत्वं मम तेजांश संभवम् अथवा बहुनैतेन किं ज्ञातेन तवार्जुन विष्टाभ्यमिदं कृष्णम् एकांस्तेन स्थितो जगत् ओम तत्सत् श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विभूति योगो नाम दशमोऽध्यायः। कृष्ण हरे कृष्ण हरे कृष्ण हरे कृष्ण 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 हरे हरे राम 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 हरे हरे राम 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 हरे हरे राम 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 हरे हरे। यस कुमुदा सप्तर्षि हरे कृष्ण प्लीज अनम्यूट। हरे कृष्ण। ओम श्री परमात्मने नमः। अथ एकादशोऽध्यायः। अर्जुन उवाच
मदनुग्रहाय परमं गुह्यमध्यात्मसंज्ञितं यत्त्वयुक्तं वचस्तेन मोहोऽयं विगतो मम भवाप्ययो हि भूतानां श्रुतौ विस्तरशो मया तत्त्वत् कमलपत्राक्ष माहात्म्यम् अपि चाव्ययम् एवमेतद्यथा तत्त्वम् आत्मानं परमेश्वर द्रष्टुम् इच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम मन्यसे यदि तच्छक्यं मया द्रष्टुम् इति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानम् अव्ययम्। श्री भगवानुवाच पश्य मे पार्थ रूपाणि शतशोऽथ सहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तथा बहून्यान् दृष्टपूर्वाणि पश्याश्चर्याणि भारत इहैकस्थं जगत्कृत्स्नं पश्याद्य सचराचरं मम देहे गुडाकेश यच्चान्यद् द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगम् ऐश्वरम्। संजय उवाच एवम् उक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परं रूपम् ऐश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुधम् दिव्यमाल्याभरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखम् दिवि सूर्या सहस्रस्य अवेद्युगापदुत्थिता यदि भासदृशी सा स्यात् भासस्तस्य महात्मनः तत्रैकस्थं जगत्कृत्स्नं प्रविभक्तम् अनेकधा पश्य देवस्य देवस्य शरीरे पाण्डवस्तदा ततः स विस्मयाविष्टः हृष्टरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत। अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्गान् ब्रह्माण्डमीशं कमलासनस्थं ऋषींश्च सर्वान् उरगांश्च दिव्यान् अनेकबाहो नरवक्त्रनेत्रं पश्यामि त्वं सर्वतोऽनन्तरूपं नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप किरीटिनं गदिनं चक्रिणं च तेजोराशिं सर्वतो दीप्तिमन्तं पश्यामि त्वं दुर्निरीक्षं समन्ताद् दीप्तानलार्कं स्तुतिमप्रमेयम् त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परन्निधानं त्वमव्यय शाश्वत धर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तम् अनन्तवीर्यम् अनन्तबाहो शशिसूर्यनेत्रं पश्यामि त्वं दीप्तहुताशवक्त्रं स्वतेजसा विश्वम् इदं तपन्तम् द्यावा पृथिव्यो हृदमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वः दृष्ट्वाद्भुतं रूपम् उग्रं तवेदं लोकत्रयं प्रव्यथितं महात्मन् अमीहित्वा सुरसङ्घा विशन्ति केचिद्विदान् प्राञ्जलयो गुणन्ति स्वस्तीत्युक्त्वा महर्षि सिद्धसङ्घाः स्तुवन्ति त्वा स्तुतिभिः पुष्कलाभिः
रुद्रादित्या वसवो ये च साध्या विश्वेश्विनो मरुतश्चोष्मपाश्च गन्धर्व यक्षा सुरसिद्ध संघः वीक्षन्ते त्वा विस्मितैश्चैव सर्वे रूपं महत्ते बहुवक्त्र नेत्रं महाबाहो बहुबाहुरुपादं बहुधरं बहुद्रंष्ट्राकरालं दृष्ट्वा लोका प्रव्यथितास्तथाहम् नभस्पृशं दीप्तम् अनेकवर्णं व्याताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिं न विन्दामि च शमं च विष्णु दंष्ट्राकरालानि च ते मुखानि दृष्ट्वैव काल नलसन्निभानि दिशो न जाने न लभे च शर्म प्रसीद देवेश जगन्निवास अमीच त्वां धृतराष्ट्रस्य पुत्रः सर्वे सहैवावमृद्धिपाल संगैः भीष्मो द्रोणसूतपुत्रस्तथासौ सहास्मदीयैरपि योध्यमुख्यैः वक्त्राणि ते त्वरमाणा विशन्ति दंष्ट्राकरालानि भयानकानि केचिद्विलग्ना दशनान्तरेषु सन्दृश्यन्ते चूर्णिते रुद्धमाङ्गैः यथा नदीनां बहवोऽम्बुवेगः समुद्रमेव विमुखा द्रवन्ति तथा तवामि नरलोकवीरः विशन्ति वक्त्राण्यभिज्वलन्ति यथा प्रदीप्तं ज्वलनं पतङ्गः विशन्ति नाशाय समृद्धवेगः तथैव नाशाय विशन्ति लोकाः तवापि वक्त्राणि समृद्धवेगः लेलीयशीघ्रसमाना समन्तात् लोकान् समग्रान् वदने ज्वलद्भिः तेजोभिरापूर्य जगत् समग्रं वासस्तवोग्रा प्रतपन्ति विष्णु आख्याहि मे को भवानुग्ररूपः नमोऽस्तु ते देववर प्रसीद विज्ञातुम् इच्छामि भवन्तम् आद्यं न हि प्रजानामि तव प्रवृत्तिम् श्रीभगवानुवाच कालोऽस्मि लोक क्षयकृत् प्रवृद्धः लोकान् समाहर्तुम् इह प्रवृत्तः वृत्तेऽपि त्वां न भविष्यन्ति सर्वे येव स्थिता प्रत्यनीकेषु योधः तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रुं भुङ्क्ष्व राज्यं समृद्धं मयैवैते निहता पूर्वम् एव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यानपि योधवीरान् मया हतास्त्वं जहिमा व्यतिष्ठः युध्यस्व जेतासि रणे सपत्नात् संजय उवाच एतत् श्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमान किरीटी नमस्कृत्वा भूय एवाह कृष्णं सगद्गदं भीत प्रणम्य अर्जुन उवाच स्थाने ऋषिकेश तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गः तस्मात् तेन नमिरन्महात्मन् करीयसे ब्रह्मणोऽप्यादिकर्त्रे अनन्तदेवेश जगन्निवास त्वमक्षरं सन् असत् तत्परं यत् त्वमादिदेव पुरुष पुराणं त्वमस्य विश्वस्य परं निधानं वेत्तासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूप वायुर्यमोऽग्नि वरुणः शशाङ्कः प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्तेस्तु सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादथ पृष्ठतस्ते
नमोऽस्तु ते सर्वत एव सर्व अनन्तवीर्यम् इति विक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः सखेति समत्वा प्रसभं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेदं मया प्रमादात् प्रणयेन वापि यत्तावहासार्थमतकृतोऽसि विहारशय्या सनभोजनेषु एकोऽथवाप्यच्युत तत्समक्षं तत्क्षामये त्वम् अहं प्रमेयम् पितासि लोकस्य चराचरस्य त्वमस्य पूज्यस्य गुरुर्गरीयान् न त्वत्समोऽभ्यस्तकुतोऽन्यः लोकत्रयेऽप्य प्रतिमप्रभाव तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वम् अहमीशम् ईड्यम् पितेव पुत्रस्य सखेव सख्युः प्रिया प्रियायार्हसि देव सोढुम् अदृष्टपूर्वं ऋषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वं द्रष्टुम् अहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्री भगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितामात्मयोगात् तेजोमयं विश्वमनन्तमाद्यं जन्मे त्वदन्येन ददृष्टपूर्वम् न वेदयज्ञैर्निर्दानैः न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपः शक्य अहं नृलोके द्रष्टुं त्वदन्येन कुरु प्रवीर मा ते व्यथा मां च विमूढभावः दृष्ट्वा रूपं घोरमिदं ममेदं व्यपेत विप्रीतमनः पुनस्त्वं तदेव मे रूपम् इदं प्रपश्य संजय उवाच इत्यर्जुनं वासुदेवस्तथोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा अर्जुन उवाच दृष्ट्वेमं मानुषं रूपं तव सौम्यं जनार्दन इदानीम् अस्मि संवृत्तः सचेता प्रकृतिं गतः श्रीभगवानुवाच सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम एव अप्यस्य रूपस्य नित्यदर्शनकाङ्क्षिणः नाहं वेदैर्न तपसः न दानेन च जेजया न शक्य एवं विदो द्रष्टुं दृष्टवानसि मां यथा भक्त्या त्वनन्यया शक्यः अहम् एवं विदोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्म कृन्मत्परमाः मद्भक्तः सङ्गवर्जितः निर्वैरः सर्वभूतेषु यः स मामेति पाण्डव ॐ तत्सद् इति श्रीमद्भगवद्गीतासु उपनिषदसु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विश्वरूप दर्शन योगो नाम एकादशोऽध्यायः। हरे कृष्ण हरे कृष्ण हरे कृष्ण हरे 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 राम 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 हरे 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 कृष्ण हरे राम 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 हरे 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 राम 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 हरे। Yes, Sunita Raghavendra, please unmute. ಹರೇ ಕೃಷ್ಣ ಮಾತಾಜಿ. ಹರೇ ಕೃಷ್ಣ ಮಾತಾಜಿ. ವಿಡಿಯೋ ಆನ್ ಮಾಡಕ್ಕಾಗುತ್ತಾ ಮಾತಾಜಿ? ಲೆಟ್ ಮಿ ಟ್ರೈ. ಓಕೆ. ಅನೇಬಲ್ ಬರ್ತಾ ಇದೆ ಮಾತಾಜಿ. ಹೌದಾ? ಹಾ. ಇಲ್ವಲ್ಲ.
द्वादशोऽध्यायः भक्तियोगः। अर्जुन उवाच एवं सततयुक्ताये भक्तास्त्वामपर्युपासते एं चाप्यक्षरमव्यक्तं तेषां के योगवित्तमः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ता तमामताः। ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवम् सन्नियम्येन्द्रियाग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। क्लेशो अधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम् मय्येव मन आधत्स्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अतः ऊर्ध्वं न संशयः। अथ चित्तं समाधातुं न शोक्नसि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तो धनञ्जय। अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमणि कर्माणि कुर्वन् सिद्धमवाप्स्यसि। अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं तथा कुरु यथात्मवान्। श्रेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानं विशिष्यते ध्यानात् कर्मफलत्यागः त्यागाच्चान्तिरनन्तरम्। अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पिता मनो बुद्धिः यो मद्भक्त्या समे प्रियः। यस्मान्नो द्विजते लोको नो द्विजते च यः हर्षमर्षभवोद्वैगैः मुक्तो यः स च मे प्रियः। अनपेक्षः शचिर्दक्षः उदासीनो गतव्यतः सर्वरम्भपरित्यागी यो मद्भक्तः स मे प्रियः। यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान्यः स मे प्रियः। समशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समः सङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित्। अनिकेतः स्थिरामतिः भक्तिमान् मे प्रियो नरः। ये तु धर्मामृतमिदं यथोक्तं पर्युपासते श्रद्धाना मत्परमः भक्तास्तेतीव मे प्रियः। ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः।
Hare Krishna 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 Hare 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 Rama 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 Hare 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 Krishna Hare Rama Rama Hare Hare. Yes, Sumana Nayak avare unmute ಮಾಡಿ. Please unmute. Sorry, ಇನ್ನೊಂದ್ಸತಿ unmute try ಮಾಡಿ ಇನ್ನೊಂದ್ಸತಿ. हरे कृष्ण. हरे कृष्ण. अथ त्रयोदशोऽध्यायः. अर्जुन उवाच प्रकृतिं पुरुषं चैव क्षेत्रं क्षेत्रज्ञमेव च एतद्वेदितुमिच्छामि ज्ञानं ज्ञेयं च केशव. श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेति तं प्राहुः क्षेत्रज्ञम् इति तद्विदः. क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत. क्षेत्रक्षेत्रज्ञयोर्ज्ञानं यथज्ञानं मतं मम तत्क्षेत्रं यच्छया द्रक्श्च यद्विकारी यतश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु. ऋषिभिर्बहुधा गीतं छन्दोभिर्विविध्यै पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः. महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः. इच्छा द्वेष सुखं दुःखं सङ्घातश्चेतना धृतिः. एतत् क्षेत्रं समासेन सविकारमुदारतम्. अमानित्वमदम्भित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः. इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्यु जरा व्याधि दुःखदोषानुदर्शनम्. असक्तिरनभिष्वङ्ग पुत्रदारगृहादिषु नित्यं च समचित्तत्वम् इष्टानिष्टोपपत्तिषु. मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्वम् अरतिर्जनसंसदि. अध्यात्मज्ञाननित्यत्वम् तत्त्वज्ञानार्थदर्शनम्. एतज्ज्ञानम् इति प्रोक्तम् अज्ञानं यदतोऽन्यथा. ज्ञेयं यतत् प्रवक्ष्यामि यज्ञात्वामृतमुश्नुते. अनादिमत्परं ब्रह्म न सत्तन्नासदुच्यते. सर्वतः प्राणिपादं तत् सर्वतोक्षिशिरोमुखं. सर्वतः श्रुतिमल्लोके सर्वमामृत्य तिष्ठति. सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृच्चैव निर्गुणं गुणभोक्तृ च. बहिरन्तश्च भूतानाम् अचरं चरमेव च सूक्ष्मत्वात् तदविज्ञेयं दूरस्थं चान्तिके च तत्. अविभक्तं च भूतेषु विभक्तमिव च स्थितं. भूतभर्तृ च तज्ज्ञेयं ग्रसिष्णु प्रभविष्णु च. ज्योतिषामपि तज्ज्योतिः तमसः परमुच्यते. ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम्. इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः. मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते. प्रकृतिं पुरुषं चैव विध्यन्नादि उभावपि विकारांश्च गुणांश्चैव विद्धि प्रकृतिसम्भवान्. कार्यकारणकर्तृत्वे हेतुः प्रकृतिरुच्यते. पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते. पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिज्ञान गुणान्. कारणं गुणसङ्गोऽस्य सदसद्योनिजन्मसु. उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः. परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः. य एवं वेति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते. ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना
अन्ये सांख्येन योगेन कर्मयोगेन चापरे अन्ये त्वेमह जानन्तः श्रुत्वानेभ्य उपासते तेऽपि जातितरन्त्येव मृत्युं श्रुतिपरायणाः यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमं क्षेत्रं क्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यन्तं यः पश्यति स पश्यति समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं न हि इनस्त्यात्मनात्मानं ततो याति पराङ्गतिं प्रकृतैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति कथात्मानम् अकर्तारं स पश्यति यथा भूत पृथग्भावम् एकस्थमनुपश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तदा अनादित्वा निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यथा सर्वगतं सौक्ष्म्यात् आकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते यथा प्रकाशयत्येक कृष्णं लोकमिमं रविः क्षेत्रं क्षेत्रि तथा कृष्णं प्रकाशयति भारत क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे क्षेत्रक्षेत्रज्ञयोगो नाम त्रयोदशोऽध्यायः। कृष्ण हरे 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 राम राम कृष्ण हरे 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 राम हरे राम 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 हरे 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 कृष्ण कृष्ण हरे कृष्ण हरे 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 राम हे राम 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 हरे हरे राम हरे राम हरे Yes, Nalini Mohan, please unmute. Please on your video. Hare Krishna Mataji. Yes, Hare Krishna. Shall I start Mataji? Yes, please. Om Shri Brahmane Namaha. Gunत्रय विभाग योगो नाम चतुर्दशोऽध्यायः। श्री भगवानुवाच परं भूय प्रवक्ष्यामि ज्ञानानं ज्ञानतमं यज्ञात्वा मुनयः सर्वे परं सिद्धिमितोताः इदं ज्ञानमुपाश्रित्य मसाधर्म्यमागता सर्गे नोपजयते प्रलयेन विहन्ति च मम योनिर्मः ब्रह्मास्मिन् गर्भं दधाम्यहं सम्भव सर्वभूतानां तो भवति भारत सर्वयोनिः कौन्तेय मूर्तयः सम्भवति याः तासां ब्रह्म महद्योनि अहं बीजप्रदः सत्वं रजस्तम इति गुणा प्रकृतिस्वभावाः निबध्नन्ति महाबाहो देहे दीनमव्ययम् तत्र सत्वं निर्मलत्वात् प्रकाशसकमनामयं ससङ्गेन बध्नाति ज्ञानसङ्गेन चानघ रजोर्गात्मकं विद्धि तृष्णासुरसमुद्भवं तन्निबध्नाति कौन्तेय कर्मसङ्गेन दीनं तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिः तन्निबध्नाति भारत सत्वं सुखे संजयति रजः कर्मणि भारत ज्ञानमात्य तु तमः प्रमादे संजयत्युत रजस्तमश्चाभूय सत्वं भवति भारत रजसत्वं तमश्चैव तमस्सत्वं रजस्त सर्वद्वारेषु देहेषु प्रकाश उपजायते ज्ञानं यदा तदा विद्यात् विवृद्धं सत्वमित्युत लोभ प्रवृत्तिरारम्भः कर्मणामशयस्पृहा रजस्येतानि जायन्ते विवृद्धे भरतर्षभ अप्रकाशो प्रवृत्तिश्च प्रमदो मोह एव च तमस्येतानि जायते विवृद्धि कुरु नन्दन यदा सत्ये प्रवृत्ते तु भयं याति देहभृत्
तदोत्तममविदं लोकान् मलान् प्रतिपद्यते रज्जति प्रलयं गत्वा कर्मसङ्गिषु जायते तदा प्रलीनस्तमसि भयोनिषु जायते कर्म न कृतस्वाहु सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमस्फलम् सत्त्वात् संजयते ज्ञानं रजसो लोभ एव च प्रमामोहो तमसो वतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्ता मध्ये तिष्ठन्ति राजसाः जगन्यगुणवृत्तिता गच्छन्ति तामसाः दृष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सो गच्छति Hare Krishna, there is a disturbance from your side. Your audio is not clear. Okay, maybe the connection problem. You can switch off your video and start, Mataji. From 19th only, you continue. Okay, Mataji. नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति गुणानेतानतीत्य त्रीन् देहि देहसमुद्भवान् जन्म मृत्युजरा जरादुःखैर्विमुक्तोऽमृतमश्नुते अर्जुन उवाच कैर्लिङ्गैस्त्रीन् गुणान् एतानतीतो भवति प्रभो किमाचारः कथं चैतान् स्त्रीन् गुणानतिवर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि वृत्तानि निवृत्तानि काङ्क्षति उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येवं योऽवतिष्ठ नेञ्जते समदुःखसुखं स्वस्थः समलोष्टास्मकाञ्चनः तुल्यप्रिया प्रियो धीरः तुल्यनिन्दात्मसंस्तुतिः मानापमानयो तुल्यो मित्रारिपक्षयो सर्वारम्भ परित्यागी गुणातीतः स उच्यते मां च यो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीत्यैतान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाम् अमृतस्य व्यवस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे गुणत्रय विभाग योगो नाम चतुर्दशोऽध्यायः श्रीकृष्णार्पणमस्तु Hare Krishna, Krishna Krishna, Hare Ram, Hare Ram, Ram Ram, Hare Hare, Hare Ram, Hare Ram. Yes, chapter 15, Neeraj. Neeraja, right? Yes, unmute. Please unmute Neeraja. Yes. Hare Krishna Mataji. Hare Krishna. Shall I start, Mataji? Yes, yes. Yes, please start. Om Paramatmane Namaha. अथ पंचदशोऽध्यायः पुरुषोत्तमयोगः श्रीभगवानुवाच ऊर्ध्वमूलं मदशाकम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते
नान्तो न चादीर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी निर्मानमोहाजितसङ्गदोषाः अध्यात्मनित्या विनिवृत्तकामः द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैः गच्छन्त्यमूढाः पदमव्ययं तत् न तद्भासयते सूर्यः न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धामा परमं मम ममैवांशो जीवलोके जीवभूतसनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानः नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजः जगद्भासयतेऽखिलं यश्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् गामाविश्य च भूतानि धारयाम्यहमोजसा उष्णामि चौषधी सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टः मत्तस्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यः वेदान्तकृद्वेदविदेव चाहम् द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्तौज्ञा परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरा यस्माक्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तमः यो मामेवमसम्मूढः जानाति पुरुषोत्तमं स सर्वविद्भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तमयोग नाम पंचदशोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे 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 कृष्ण हरे राम हरे हरे राम राम हरे हरे राम राम राम। Yes, Mittal, Hare Krishna. Please unmute. Hare Krishna. Hare Krishna. Am I audible? Yes, yes. Yes, please start. अथ षोडशोऽध्यायः
दैवासुरसम्पद्विभागयोग श्रीभगवानुवाच अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः दानन्दमश्च यज्ञश्च स्वाध्यायस्तपहार्जवम् अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनम् दयाभूतेष्वलोलुप्त्वम् मार्दवम् ह्रीरचापलम् तेजः क्षमा धृतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदन् दैवीम् अभिजातस्य भारत दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थ सम्पदमासुरीम् दैवी सम्पद्विमोक्षाय निबन्धायासुरीमता मा शुचः सम्पदं दैवीम् अभिजातोऽसि पाण्डव द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्त आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः न शौचन्नापि चाचारो न सत्यन्तेषु विद्यते असत्यमप्रतिष्ठन्ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम् एतान् दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः काममाश्रित्य दुष्पूरन् दम्भमानमदान्विताः मोहाद् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः चिन्तामपरिमेयाञ्च प्रलयान्तामुपाश्रिताः कामोपभोगपरमा एतावदिति निश्चिताः आशापाशशतैर्बद्धाः कामक्रोधपरायणाः ईहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान् इदमद्य मया लब्धम् इमं प्राप्स्ये मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रुः हनिष्ये चापरानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी आढ्योऽभिजनवानस्मि कोऽन्योऽस्ति सदृशो मया यक्ष्ये दास्यामि मोदिष्य इत्यज्ञानविमोहिता अनेकचित्तविभ्रान्ता मोहजालसमावृता प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च आत्मसम्भाविताः स्तब्धा धनमानमदान्विताः यजन्ते नाम यज्ञैस्ते दम्भेनाविधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिताः
मामात्मपरदेहेषु प्रद्विषन्तोऽभ्यसूयका तानहं द्विषतः क्रूरान् संसारेषु नराधमान् क्षिपाम्यजस्रमशुभान् आसुरीष्वेव योनिषु आसुरीं योनिमापन्ना मूढा जन्मनि जन्मनि मामप्राप्यैव कौन्तेय ततो यान्त्यधमां गतिम् त्रिविधं नरकस्येदं द्वारन्नाशनमात्मनः कामः क्रोधस्तथा लोभस्तस्मादेतत्त्रयं त्यजेत् एतैर्विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परां गतिम् यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिम् तस्मात् शास्त्रं प्रमाणन्ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसम्पद्विभागयोगो नाम षोडशोऽध्यायः। हरे कृष्णा हरे हरे कृष्णा हरे कृष्णा कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण हरे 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 राम हरे हरे राम हरे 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 राम राम हरे हरे। यस सीता रत्ना राव। हरे कृष्णा माता जी प्लीज अनम्यूट। हरे कृष्ण माता जी। हरे कृष्ण माता जी। अथ सप्तदशोऽध्यायः केळिस्तला मैडम? हाँ यस यस। अर्जुन उवाच ये शास्त्राविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्णा सत्त्वमाहो रजस्तमः। श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत। श्रद्धामयोऽयं पुरुषो यो यच्छ्रद्धा स एव सः। यजन्ते सात्विका देवान् यक्ष रक्षांसि राजसाः प्रेतान् भूतगणांश्चान्ये यजन्ते तामसा जनाः। अशास्त्राविहितं घोरं तप्यन्ते ये तपो जनाः दम्भाहंकार संयुक्ताः कामरागबलान्विताः कर्षयन्ता शरीरस्थं भूतग्राममचेतसः मां चैवान्ता शरीरस्थं तान् विद्यासुरनिश्चयान्। आहारास्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञास्तपस्तथा दानं तेषां भेदमिमं शृणु। आयु सत्त्वबलारोग्या सुखा प्रीतिविवर्धनाः रस्या स्निग्धा स्थिरा हृद्याः आहारा सात्विका प्रियाः। कट्वा अम्ला लवणात्युष्णा तीक्ष्णरूक्षा विदाहिनः आहारा राजसस्येष्ठा दुःखशोकामयं प्रदाः। यातयामां गतरसं पोति पर्योषितं च यत्
उत्तिष्ठामभिचामेध्यं भोजनं तामसप्रियम् अफलाकाङ्क्षिभिर्यज्ञो विधिद्रष्टो य युज्यते इष्टव्या मे वेति मनः समाधाय स सात्विकः अभिसन्धाय तु फलं दम्भार्थमपि चैव यत् युज्यते भरतश्रेष्ठ तं यज्ञं विद्धि राजसं विधिहीनामसृष्टानं मन्त्रहीनम् अदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्ष्यते देवाद्विजा गुरुप्राज्ञा पूजनं शौचमार्जवम् ब्रह्मचर्यम् अहिंसा च शारीरं तप उच्यते अनुद्वेगाकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यासनं चैव वाग्मयं तप उच्यते मना प्रसादा सौम्यत्वं मौनमात्मा विनिग्रहः भावसंशुद्धिरित्येता तपो मानस उच्यते श्रद्धया परया तप्तं तपस्तत्रिविधं नरैः अपलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्ष्यते सत्कारमान पूजार्थं तपोडम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसं चलमध्रुवम् मूढग्राहेणात्मनो यत् पीडया क्रियते तपः परस्योत्सारणार्थं वा तत्तामसमुदारतम् दातव्यामिति यद्दानं दीयते अनपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतं यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसं स्मृतम् आदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतम् अवज्ञातं तत्तामसमुदारतम् ओम तत्सदिति निर्देशो ब्रह्मणा त्रिविधा स्मृतः ब्रह्मणास्तेन वेदाश्च यज्ञाश्च विविधा पुरा तस्मादो विच्युदारत्य यज्ञदानातपक्रियाः प्रवर्तन्ते विधानोक्ता सततं ब्रह्मवादिनाम् तदित्या अभिसन्धाय फलं यज्ञातपक्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते प्रशस्ते कर्मणि तथा सच्चब्दापातयुज्यते यज्ञे तपसि दाने च स्थिति सदिति चोच्यते कर्म चैव तदर्थीयं सदित्येवाभिधीयते अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् असादित्युच्यते पार्थ न च तत्प्रेत्य नो इह ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्यायः। हरे कृष्ण हरे कृष्ण हरे कृष्ण हरे कृष्ण कृष्ण हरे राम हरे राम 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 हरे हरे राम राम हरे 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 राम हरे राम कृष्ण हरे कृष्ण हरे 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 हरे। यस राजम्मा हरे कृष्ण। यस प्लीज स्टार्ट ಮಾಡಿ ರಾಜಮ್ಮ ಅವರೇ ಅನ್ಮ್ಯೂಟ್ ಮಾಡಿ ಸಾರಿ 39 श्लोकास माताजी। यस यस ओके माताजी। ओम नमो भगवते वासुदेवाय अथ अष्टदशोऽध्यायः मोक्षसन्न्यासयोगः। अर्जुन उवाच सन्न्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च ऋषिकेश पृथक् केशिनिसूदन। श्रीभगवानुवाच काम्यानां कर्मणां न्यासं सन्न्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणाः। त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणः यज्ञदाना तपः कर्म नात्याज्यमिति चापरे। निश्चयं शृणु मे तत्र त्यागे भरतसत्तमा त्यागो हि पुरुषव्याघ्र
त्रिविधः सम्प्रकीर्तितः यज्ञदान तपः कर्म नात्याज्यं कार्यमेव तत् यज्ञोदानं तपश्चैव पावनानि मनीषिणाम् एतान्यपि तु कर्माणि संगं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम् नियतस्य तु सन्न्यासः कर्मणो नोपपद्यते मोहात् तस्य परित्यागः तामसः परिकीर्तितः दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेत् सा कृत्वा राजसं त्यागं नैव त्यागफलं लभेत् कार्यमित्येव यत्कर्म नियतं क्रियते अर्जुन संगं त्यक्त्वा फलं चैव सा त्यागः सात्विको मतः नाद्वेष्ट्या कुशलं कर्म कुशलेनानुषज्यते त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशयः न हि देहाभृता शक्यं त्यक्तुं कर्माण्यशेषतः यस्तु कर्म फलत्यागी सा त्यागीत्यभिधीयते अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलं भवत्यत्यागीनां प्रेत्य न तु सन्न्यासिनां क्वचित् पञ्चैतानि महाबाहो कारणानि निबोध मे सांख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानं तथा कर्ता करणं च पृथग्विधं विविधाश्च पृथक् चेष्टाः दैवं चैवात्र पंचमम् शरीरवाग्मिनोभिर्यत् कर्म प्रारभते नरः न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः पश्यत्य कृतबुद्धित्वात् नासा पश्यति दुर्मतिः यस्य नाहङ्कृतो बाहो बुद्धिर्यस्य न लिप्यते अत्वापि सा इमान् लोकान् नाहन्ति न निबध्यते ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना हरणं कर्म कर्तेति त्रिविधः कर्म संग्रह ज्ञानं कर्म च कर्ता च त्रिधैवा गुणभेदतः प्रोच्यते गुणसंख्याने यथा वच्छृणुतान्यपि सर्वभूतेषु येनैकं भावमव्ययमीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकम् पृथक्त्वेन तु यज्ज्ञानं नानाभावान् पृथग्विदान् वेति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसम् यत्तु कृत्स्नावदेकस्मिन् कार्ये सक्तमहैतुकम् अतत्त्वार्थवदल्पञ्च तत्तामसमुदाहृतम् नियतं सङ्गरहितम् अरागद्वेषतः कृतम् अफलप्रेप्सुना कर्म यत्तत् सात्विकमुच्यते यत्तु कामेप्सुना कर्म साहंकारेण वा पुनः क्रियते बहुलायासं तद्राजसमुदाहृतम् अनुबन्धं क्षयं हिंसाम् अनपेक्ष च पौरुषम् मोहदारभ्यते कर्म यत्तत्तामसमुच्यते मुक्तसङ्गोहन संहादि धृत्युत्साहसमन्वितः सिद्ध्या सिद्ध्यो निर्विकारः कर्ता सात्विकः उच्यते रागी कर्म फलप्रेप्सुः
लुब्धो हिंसात्मको शुचिः हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः अयुक्तः प्राकृतः स्तब्धः कटो शटो नैकृतिको लसः विषादी दीर्घसूत्री च कर्ता तामस उच्यते बुद्धेर्भेदं धृतेश्चैव गुणतस्त्रिविधं शृणु प्रोच्यमानामशेषेण पृथक्त्वेन धनुञ्जय प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धं मोक्षं च या वेत्ति बुद्धिः सा पार्थ सात्विकी यया धर्म अधर्मं च कार्यं चाकार्यमेव च अयतावत् प्रजानाति बुद्धिः सा पार्थ राजसी अधर्मं धर्ममिति या मन्यते तमसावृताः सर्वार्थान् विपरीतांश बुद्धिः सा पार्थ तामसी धृत्या यया धारयते मनः प्राणेन्द्रिया क्रियाः योगेन व्यभिचारिण्या धृतिः सा पार्थ सात्विकी यया तु धर्म कामार्थान् धृत्या धारयते अर्जुन प्रसंगेन फलाकांक्षी धृतिः सा पार्थ राजसी यया स्वप्नं भयाशोकं विषादं मदमेव च न विमुञ्चन्ति दुर्मेधाः धृतिः सा पार्थ तामसी सुखं त्रिदानीं त्रिविधं शृणु मे भरतर्षभ अभ्यासाद्रमते यत्र दुःखान्तं च निगच्छति यत्तदग्रे विषमिव परिणामेऽमृतोपमम् तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजम् विषयेन्द्रिया संयोगात् यत्तदग्रे अमृतोपमम् परिणामे विषमिव तत्सुखं राजसं स्मृतम् Yes, Jayalakshmi avare, Hare Krishna. Please unmute. Hare Krishna. Hare Krishna Mataji. Hare Krishna. Start ಮಾಡಿ. न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्त्वं प्रकृतिर्जैर्मुक्तं यदेभिः स्यात् त्रिभिर्गुणैः ब्राह्मणक्षत्रियविशां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः शमोदमस्तपः शौचं क्षान्तिरार्जवमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्मकर्मा स्वभावजं शौर्यं तेजो धृतिर्दाक्ष्यं युद्धे चाप्यापलायनं दानमीश्वरभावश्च क्षात्रं कर्म स्वभावजं कृषि गोरक्ष्य वाणिज्यं वैश्यकर्मा स्वभावजं परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजं स्वे स्वे कर्मण्यभिरतः संसिद्धिं लभते नरः स्वकर्मनिरतः सिद्धिं यथा विन्दति तच्छृणु यत प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषम् सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भा हि दोषेण धूमेनाग्निरिवावृताः
असक्त बुद्धि सर्वत्र जितात्मा विगत स्पृहः नैष्कर्म्य सिद्धिं परमां संन्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्मा तथाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्ध्या विशुद्धया युक्तो धृत्यात्मानं नियम्य च शब्दादीन् विषयान् त्यक्त्वा रागद्वेषव्युदस्य च विविक्तसेवी लघ्वाशी यथा वाक्कायमानसः ध्यानयोगपरो नित्यं वैराग्यं समुपाश्रितः अहंकारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममः शान्तो ब्रह्मभूयाय कल्पते ब्रह्मभूत प्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते परां भक्त्या मामभिजानाति यावान् यश्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरं सर्वकर्माण्यपि सदा कुर्वाणो मद्व्यपाश्रयः मत्प्रसादादवाप्नोति शाश्वतं पदमव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्तः सततं भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि अथ चेत् त्वमहङ्कारात् न श्रोष्यसि विनङ्क्ष्यसि यदहङ्कारमाश्रित्य न योत्स्य इति मन्यसे मिथ्यैष व्यवसायस्ते प्रकृतिस्त्वां नियोक्ष्यति स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् करिष्यस्यवशोऽपि तत् ईश्वरः सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यति शाश्वतम् इति ते ज्ञानमाख्यातं गुह्याद् गुह्यतरं मया विमृश्यैतदशेषेण यतेच्छसि तथा कुरु सर्वगुह्यतमं भूयः शृणु मे परमं वचः इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितं मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इदं ते न तपस्काय न भक्ताय कदाचन न च शुश्रूषवे वाच्यं न च मां योऽभ्यसूयते य इमं परमं गुह्यं मद्भक्तेष्वाभिधास्यति भक्तिं मयि परां कृत्वा मामे वैष्यत्य संशयः न च तस्मान् मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्मात् अन्य प्रियतरो भुवि अध्येष्यते च इमं धर्म्यं संवादमावयोः ज्ञानयज्ञेन तेनाहम् इष्टस्यामिति मे मतिः श्रद्धावाननसूयश्च शृणुयादपि यो नरः सोऽपि मुक्तः शुभान् लोकान् प्राप्नुयात् पुण्यकर्मणां कच्चिदेतच्छ्रुतं पार्थ त्वय्यैकाग्रेण चेतसा कच्चिदज्ञानसम्मोहः प्रनष्टस्ते धनञ्जय अर्जुन उवाच नष्टो मोहः स्मृतिर्लब्धा त्वत्प्रसादान्मयाच्युत स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव सञ्जय उवाच इत्यहं वासुदेवस्य
पार्थस्य च महात्मनः संवादमिममश्रौषम् अद्भुतं रोमहर्षणं व्यासप्रसादात् श्रुतवान् एतद् गुह्यमहं परं योगं योगेश्वरात् कृष्णात् साक्षात् कथयतः स्वयं राजन् संसृत्य संवादमिममद्भुतं केशवार्जुनयोः पुण्यं हृष्यामि च मुहुर्मुहुः तच्च संसृत्य रूपमद्यद्भुतं हरेः विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे मोक्ष संन्यास योगो नाम 18 हरे कृष्ण हरे कृष्ण कृष्ण हरे हरे राम हरे राम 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 हरे हरे कृष्ण हरे कृष्ण हरे हरे राम हरे राम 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 हरे हरे भगवद गीता ग्रंथराज की जय श्रील प्रभुपाद की जय श्रील गुरुदेव की जय हरे कृष्णा प्रभु जी हरे कृष्णा प्लीज स्टे इन द मीटिंग फॉर 5 minutes हरे कृष्णा प्रभु जी हरे कृष्णा हरे कृष्णा Hare Krishna, yes. Hare Krishna, everybody. So happy to see everybody. This is going on, I think, for more than 1.5 years. Everybody chanting Hare Krishna. So this opportunity you took, you spent 3 hours of your valuable time hearing the words coming from Krishna's lotus mouth and the Bhagavad Gita Parayana. It is said in the Bhagavad Gita that the austerity for the speech is Shastra Parayana. We should regularly hear the Shastra, and hearing Bhagavad Gita is so very, very auspicious. There are many, many Mahatmyas. Vishnu Padam Avapnoti Bhaya Shokadi Varjita. Mahatmya says that just by chanting Krishna Nama, hearing Bhagavad Gita, we can reach the lotus feet of Krishna. So thank you all. Continuing the chanting, please continue this. Seriously read the Bhagavad Gita. I think most of you are already involved in our course here and there. We also be involved in the regular study of Bhagavad Gitas, various courses we are doing. We have something very wonderful, some good news for you. The temple design is now almost, we got a 3D also of it. We have, this is the, I think, the video. You can have a look. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare.
Hare Krishna. So this is the temple coming up. Will be the main temple. Something like 5,000 square feet big hall. And this side is the ashram. Back side is a huge guest house. There is also restaurant there, Big Govinda. There is a huge 2-story steam kitchen. There is open air auditorium. So there are all the facilities. And Kalyani, everything has come in this. Around 1.5 acres, 75,000 square feet is the total construction. Roughly it will cost 15 crores, little more maybe. And temple hall, Annadana hall, Govinda's restaurant, full steam kitchen. This will be, festivals, thousands of people we have to be ready. So we're making a big steam kitchen also, apart from a normal kitchen. Goshala, small Goshala here. We'll develop that project somewhere else, big project. Guest rooms, Brahmachari Ashram, open auditorium, seminar. So this is going to come soon. So I think all of you are already participating. And it's our temple. I hope it comes quickly. And those who, because this is very new, something is coming. What? Akshaya Tritiya is coming on 3rd, within a week. So those who have not participated, think about it. I will just give you the link, but I don't think link is difficult. You can locate from our website also, but I'll give you some links here, which you can keep with you. Okay, so it will help you to do some significant seva so that the temple finishes. We want to finish it early. Now, this is just a graphic design, and we are going to improve a lot as we keep developing. We'll keep improving things in the temple, so you can also participate. Yes. Thank you, everybody. Hare Krishna. Hare Krishna. Yes, Mataji. Hare Krishna, Guruji. Thank you so much. Yes, on behalf of ISKCON Bangalore, I would like to sincerely thank all the reciters for their time and effort, and also all the devotees for joining us to make this program a great success. We are grateful for the continued support each of you have displayed and appreciate your generous contributions for our noble cause. You may contribute through the link shared in the chat box. Hare Krishna. Thank you so much. I'll leave Mataji. You continue. Yes, Hare Krishna. Thank you. Hare Krishna. Yes. So those of you who have sent your numbers for reciting shlokas, I'll note down. But you have not, some people have not written their phone number.